ॐ श्री सुब्रह्मण्येश्वर स्वामिने नमः। विप्र उवाच शृणु स्वामिन् वचो मेद्या कष्टं मे विनिवारय सर्वब्रह्माण्डनाथस्व मतस्ते शरणं गतः। अजमेधाध्वरं कर्तुम् आरम्भं कृतवानहं सोजो गतो गृहन्मेहि त्रोटयित्वा स्वबन्धवम्। न जाने स गतः कुत्रान्वेषणं तत्कृतं बहु न प्राप्तो तस्य बलवान् भङ्गो भवति मे क्रतोः। पार्वतीनन्दनः स्कन्दः परमेकः परं तपः परमात्मत्मदः स्वामी सतां चाशरणार्थिनां। दीननाथा महेशा शङ्करासुत त्रैलोक्यनाथ प्रभो मया दिशा समागतोऽस्मि शरणं मां पाहि विप्रप्रिया। त्वं सर्वप्रभुप्रियः किल विधब्रह्मादिदेव्यैस्तुतस्त्वं मायाकृतिरात्मभक्तसुखदो रक्षापरो मायिकः। भक्तप्राणगुणाकरस्त्रिगुणोतो भिन्नोऽसि शम्भुप्रियः। शम्भुः शम्भुः प्रसन्नसुखदः सच्चित्स्वरूपो महन्। सर्वज्ञस्त्रिपुरघ्नशङ्करसुतः सत्प्रेमवश्यः सदा षडत्वः प्रियसाधुरानत्तप्रियः सर्वेश्वरशङ्करः। साधुद्रोहकरघ्नशङ्करगुरो ब्रह्माण्डनाथो प्रभुः सर्वेषाममरादिसेवितपदो मां पाहि सेवाप्रिया। वैरिभयकरशङ्करजनशरणस्य वन्दे तव पदपद्मं सुखकरणस्य विज्ञप्तिं मम कर्णे स्कन्दनिदेहि निजभक्तिं जनचेतसि सदा विदेहि। करोति किं तस्य बली विपक्षो दक्षोऽपि पक्षो भयपार्श्वगुप्तः। किन्तक्षकोऽप्यामिषभक्षको वा त्वं रक्षको यस्य सदक्षमानः। विबुधा गुरुरपि त्वां स्तोतुमीशो न हि स्यात् कथय कथमहं स्वां मन्दबुद्धिर्वराश्चयः। सुचिरसुचिरनार्यो यादृशस्तादृशो वा। पदकमलपरागं स्कन्दते प्रार्थयामि। हे सर्वेश्वर भक्तवत्सलकृपासिन्धो त्वदीयोऽस्म्यहं भृत्यः स्वस्य नासेवकस्य गुणपस्यागशतं सत्प्रभो। भक्तिं क्वापि कृतां मनागपि विभो जनासि भृत्यर्थिः। त्वत्तो नास्त्यपरो विता न भगवान् मा सर्वः पामरः। कल्याणकर्ता कलिकल्मषघ्नः कुबेराबन्धुः करुणार्धचित्तः। त्रिषट्कनेत्रो रसवक्त्रशोभी यज्ञं प्रपूर्णं कुरु मे गुहत्वम्। रक्षकत्वं त्रिलोकस्य शरणागतवत्सलः यज्ञकर्ता यज्ञभर्ता हरसे विघ्नकारिणां विघ्नवारणसाधूनां सर्गकारण सर्वतः पूर्णं कुरु ममेशासा सुतयज्ञा नमोऽस्तु ते। सर्वत्राता स्कन्दहित्वं सर्वज्ञाता त्वमेव हि। सर्वेश्वरस्वमीशानो निवेशासकलावनः। सङ्गीतज्ञस्त्वमेवासि वेदविज्ञः परः प्रभुः। सर्वस्तातविधाता त्वं देवदेवः सतां गतिः। भवानी नन्दनः शम्भुतनयो वयो नः स्वराट्। ध्याता ध्येयः पितॄणां हि पिता योनिः सदात्मनाम्। इति श्री शिवमहापुराणे रुद्रसंहितायां कुमारखण्डे षष्ठोऽध्याये श्रीकुमारस्तुतिः सम्पूर्णम्।